च सर्वे च नमो व्याय च प्रथमाय च नमः आसवे च आजिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च वसन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगर्भाय च निगधन्याय च बध्याय च नमः शोभ्याय च प्रतिष्ठाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो ऊर्वजाय च कल्याय च नमो वन्याय च गत्याय च नमः सवाय च रथसाय च नमः सुरेणाय च सुरथाय च नमः सूराय च भवेदिने च नमो बिल्लिने च कवचिने च नमो वर्मिणे च परूथिने च नमः सुताय च सुष्टसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रांशाय च नमो निखङ्गिने च युधिमते च तीक्ष्णे खगे च आयुधिने च नमः स्वायुधाय च सुधर्मने च नमः सुयाय च पत्याय च नमः काव्याय च दैत्याय च नमः कुल्याय च सहस्याय च नमो नादेयाय च वैशन्ताय च नमः गोप्याय च अभ्याय च नमो वेद्याय च अभ्याय च नमो वेद्याय च